वक्रतुण्डाय धीमहि तन्नो प्रचोदयात्। गणपतिं लम्बोदरं सुन्दरं पश्यन्तं मदगन्धमधुपं व्यायोनिताय ॐ गणपतिदेवताय मन्त्रपुष्पं समर्पयामि। परमर्पितं समर्पयामि ततं समर्पयामि। ॐ गं गणपति स्वादं गं गणपति ॐ गं गणपति स्वादं गं गणपति ॐ गं गणपति स्वादं गं गणपति स्वादं नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं गुरुवारुकैमद्रवात् मृत्युमोक्षं महामृतात्। ॐ नमः शिवाय स्वाहा। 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 ॐ महादेवाय स्वाहा। ॐ महादेवाय स्वाहा। ॐ महादेवाय नमः। ॐ शङ्ककारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिविद्याधराय पुत्र महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। संकटमोचनं हनुमनाय स्वाहा। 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 ॐ राम लक्ष्मण पूर्वजं रघुवरं सीतापति सुन्दरं काकुत्स्थं करुणां करं गुणनिधे प्राप्यां धार्मिकं राजेन्द्र सत्य सन्दर्शनतां श्यामया शान्तमूर्तिं वन्दे लोकातिलकं राघवराणारिं। ॐ रामचन्द्राय स्वाहा। ॐ रामचन्द्राय स्वाहा। ॐ रामचन्द्राय स्वाहा। जगन्नाथाय स्वाहा। ॐ भगवद्भ्याय स्वाहा। सुधर्माय स्वाहा। नमस्ते महामाये त्रिपटे पूजयते शंख चक्र गदा हस्ते महालक्ष्मी नमस्ते। महालक्ष्मी दिव्याय स्वाहा। ॐ महालक्ष्मी दिव्याय स्वाहा। ॐ महालक्ष्मी दिव्याय स्वाहा। ॐ।